वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। दुग्धेन धेनुः कुसुमेन वल्ली शीलेन भार्या कमलेन तोयम् गुरुं विना भाति न चैव शिष्यः शमेन विद्या नगरी जनेन। विघ्न विरहितां विनयाधृतां विद्यां प्रति सदैव श्रद्धा समन्विताः अयि प्रियाः वार्तावली वीक्षकाः। श्रद्धा समन्वितां गुरु शिष्य परंपरां प्रति च सदैव अनुरक्ताः संस्कृतमानसाः प्रियदर्शकाः नमोस्तु भवद्भ्यः भवतीभ्यः च। वार्तावल्याः शिक्षक दिवसावसर विशिष्टे अंके सर्वादौ प्रस्तुमः वयं कर्मस्वरूपावबोधकं संप्रेरकं हि सुभाषितम् एतत्। कर्मणा जायते जन्तुः कर्मणैव विलीयते। सुखं दुःखं भयं क्षेमं कर्मणैवाभिपद्यते कर्मणैवाभिपद्यते। कर्म से ही जीव की उत्पत्ति होती है तथा अपने कर्म के कारण ही वह विलीन हो जाया करता है। सुख दुख भय और अभय जैसी सभी स्थितियां भी इसी कर्म से ही जुड़ी कही गई हैं। A living being takes birth through the force of karma and meets its end through the same. All states of existence, joy and sorrow, fear and fearlessness are but manifestations of karma. सम्यक् सुभाषितात् परं वयम् अपि कर्मलीनाः सम्प्रति वर्धामहे अग्रिम प्रभागं प्रति। सत्यं स च प्रभागः अस्माकः प्रवाहि वार्तारूपः। तर्हि आयान्तु अविलम्बम् अवलोकयामः प्रवाहि वार्ताः एताः। राष्ट्रपति पदासीना द्रौपदी मुर्मू वर्या नवदिल्ल्यां 68 संख्याकेभ्यः शिक्षकेभ्यः ऐषमः राष्ट्रिय शिक्षक पुरस्कारान् प्रदत्तवती। एतेषु शिक्षकेषु केन्द्रीय संस्कृत विश्वविद्यालयीयः गणेश टी पंडित इत्यसौ अपि पुरस्कृतः। पूर्व राष्ट्रपतेः डॉक्टर सर्वपल्ली राधाकृष्णन् वर्यस्य जयन्तीम् उपलक्ष्य शिक्षक दिवसस्य पूर्वसन्ध्यायां प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रिय पुरस्कार विजेतृभिः शिक्षकैः समं संवादं समाचर्य कथितवान् यत् राष्ट्रसेवायां संलग्नानां शिक्षकाणां समर्पणभावः एव समाजाय प्रेरणादायकः अस्ति। प्रधानमन्त्री नरेन्द्र मोदी शंघाई सहयोग संघटन शिखर सम्मेलनस्य पूर्णसत्रोपवेशनं सम्बोधितवान्। सहैव असौ चीनदेशीयेन राष्ट्रपतिना समं विभिन्नेषु द्विपक्षीय विषयेषु विचार विमर्शमपि कृतवान्। एतस्मिन् अवसरे प्रधानमन्त्रिणं नरेन्द्र मोदिनं समेत्य रशियादेशीय राष्ट्रपतिः व्लादिमीर पुतिन इत्यसौ अनेके च वैश्विक नेतारः विभिन्न प्रकल्पान् अङ्गीकृतवन्तः। प्रधानमन्त्री नरेन्द्र मोदी सेमिकॉन इंडिया इत्यत्र मुख्य कार्यपालकाधिकारिणां सम्मेलने सहभागितां कृतवान्। भारते अनुक्रमं शक्तिसम्भृत स्थायित्वयुतस्य अर्धचालक पारिस्थितिकीतन्त्रस्य प्रवर्धनार्थं वस्तुतः आयोजिते एतस्मिन् सम्मेलने प्रधानमन्त्री प्रतिपादितवान् यत् भारते निर्मितं चिप इति जगति बृहत्तमं परिवर्तनम् आनेष्यति इति अवश्यम्। प्रधानमन्त्रिणा प्रतिबद्धतानुगुणं दीपावली पर्वणः प्राक् केन्द्रप्रशासनेन बृहत्तमः उपहारः प्रदत्तः। सेप्टेम्बर मासस्य 22 दिनाङ्कतः दैनिकजीवने उपयुज्यमानानि वस्तूनि अथ यानानि भविष्यन्ति अल्पार्घतायुतानि। आधुनिक वञ्चक्रमपरेण वस्तुसेवाकरगतेन परिष्करणेन एतेन लाभान्विताः भविष्यन्ति सामान्यजनाः। भारतं समागतः भूटानदेशस्य प्रधानमन्त्री दाशो शेरिंग तोब्गे इत्येषः राजगीरस्थले रॉयल भूटान इत्येतस्य बौद्धमन्दिरस्य विधिपुरस्सरम् उद्घाटनं कृतवान्। तदनु भूटानदेशीय प्रधानमन्त्री अयोध्यानगर्यां स्थिते पवित्रे राममन्दिरे रामललास्वरूपस्यापि दर्शनं पूजनं च अनुष्ठितवान्। इन्दौरस्थिते भारतीय प्रबन्धन संस्थाने संस्कृत सम्भाषण कार्यशालायाः उद्घाटनम् एतस्य संस्थानस्य निदेशकः प्रोफेसर हिमांशु रायः कृतवान्। संस्कृत भाषायाः महत्त्वं प्रकाशयन् असौ संस्कृतम् अध्येतुं संस्कृत प्रेमिणः प्रेरितवान्। संयुक्त राज्य अमेरिका देशे आजीविका न्यूनता प्रातिशत्यं गत 4 वर्षस्य उच्चतम स्तरे अस्ति। अर्थव्यवस्था विशेषज्ञानाम् अनुसारं ट्रम्प नीतयः उत्तरदायिन्यः सन्ति। राष्ट्रियाः विश्वस्तरीयाः आर्थिक्यः सांस्कृतिक्यः च वार्ताः सर्वैः अवलोकिताः। अधुना तु क्रमः साक्षात्
संस्कृत जगता संबद्धस्य वशिष्ठस्य वृत्तस्य। एतेन वृत्तविशेषेण ज्ञास्यन्ति भवन्तः संस्कृतं कथं विविधेषु विद्यालयेषु विशेषतः सम्प्रसार्यमाणम् इति। कः च अस्ति विद्यालयविशेषः एषः, क्व च अस्ति अवस्थितः इति ज्ञातुं पश्यन्तु एतं संस्कृतसंसारणाय सिद्धं वृत्तविशेषं हि एतम्। ननु शिक्षा प्रत्येकमपि जनाय भवति आवश्यकी। केचन एतां पारम्परिकरीत्या गुरुकुलेषु समाप्नुवन्ति, केचन च आधुनिकपद्धत्या सामान्यविद्यालयेषु। परं सन्ति तादृशानि अपि अनेकानि संस्थानानि यत्र प्राचीनार्वाचीनयोः ज्ञानपरम्परयोः शिक्षणपद्धत्योः वा भवति अनुप्रयोगः। एतस्मिन् एव क्रमे राजते ग्रेटर नोएडा इत्यत्र स्थितः सेंट जोन्स इत्याख्यः विद्यालयविशेषः एषः। भवतु नाम आङ्ग्लमाध्यमिकः क्रिस्तीयमतावलम्बिभिः च सञ्चाल्यमानः एषः विद्यालयः, परं भारतीयभाषाभ्यः विशेषरूपेण च संस्कृतार्थम् अयं कृतसङ्कल्पः अस्ति। शिक्षणक्रमे अत्र संस्कृतस्य अनिवार्यविषयत्वेन पाठनं भवति इति विशेषः। हमारे विद्यालय में कक्षा 6ठी से 8वीं तक संस्कृत को एक अनिवार्य विषय के रूप में पढ़ाया जाता है। आधुनिकवाद्यानां प्रशिक्षणेन सह शास्त्रीयसङ्गीतप्रशिक्षणम् अपि बालेभ्यः अत्र दीयते। खेलक्रमे अपि असौ कथमपि पृष्ठतः नास्ति। बौद्धिकविकासेन सह छात्राणां शारीरिकविकासार्थं पर्याप्तावसरान् कल्पयति अयं विद्यालयः। विभिन्नविषयाणां प्रयोगशालाभ्यः प्रायोगिकं ज्ञानम् अत्र प्रदीयते। भवतु नाम गणितविषयिणी प्रयोगशाला, अभियान्त्रिकी वा। प्रशासनेन विशिष्टोपक्रमार्थम् एतस्य विद्यालयस्य बहुधा प्रमाणपत्रप्रदानपुरस्सरं सम्माननमपि कृतम्। योग वैदिक गणितादि विषयैः सह संस्कृतार्थं विशिष्टं साधयति एतत् संस्थानम्। अथ यथावसरं संस्कृतसभाः अत्र आयोज्यन्ते। छात्राः एव सभायां संयोजनादिकं सर्वं कुर्वन्ति। मंच संचालनात् आरभ्य विभिन्न प्रस्तुतिः यावत् सर्वं कुर्वन्ति। संगीत नाटक नृत्यादीनाम् अपि सुन्दरतया प्रस्तुतिः संस्कृतसभायाः एव अङ्गभूता। संस्कृतसम्भाषणाभ्यासमपि छात्राः अत्र कुर्वन्ति, तस्माच्च लाभान्विताः भवन्ति। मम नाम सान्वी। संस्कृतं मह्यम् अतीव रोचते। एषा देवभाषा मम वाक्शुद्धिं करोति। नूतनशिक्षानीत्यनुसारं शिक्षणम् अधिगमः च स्यात्। तदर्थम् अत्रत्याः छात्राः, शिक्षकाः, प्राचार्या चापि सन्ति सन्नद्धाः। जानीमः यत् संस्कृतभाषा अत्यन्तं प्राचीना समृद्धा च अस्ति। राष्ट्रियशिक्षानीतौ संस्कृतद्वारा राष्ट्रस्य सर्वविधविकासः कल्पितः अस्ति। वयं शिक्षकाः अपि एतदर्थं सर्वथा सन्नद्धाः स्मः। I strongly believe it's a divine language. It is a treasure of knowledge and heritage.
So, by integrating Sanskrit into the curriculum, what I feel is it plays a vital role in character building of children, in providing them clarity of thoughts, in nurturing discipline among the students, which is the core necessity as an educational institute. And St. John's School's vision is knowledge is light. This vision is inspired by the ancient Vedic prayer, Asatoma Sadgamaya, Tamasoma Jyotirgamaya. एतादृशाः विविधविद्यालयाः नूनं संस्कृताध्ययनक्रमे इतोपि विशिष्टं साधयन्तु। प्राचीनार्वाचीनज्ञानं च अवलम्ब्य अधिविश्वं भारतीयज्ञानपरम्पराः प्रसारयन्तु। गवीषद्विवेदि विहितं वार्तावलीवृत्तं डीडी न्यूज़। पूर्णे तटाके त्रिषितः सदैव भूतेऽपि गेहे क्षुधितः समूढः। कल्पद्रुमे सत्यपि वै दरिद्रः गुरुवादि योगेऽपि हि यः प्रमादी। दर्शकाः नूनं गुरूणां सान्निध्यं समवाप्य एव विद्यार्जनं किं वा शिक्षणं भवति सर्वथा सफलम् इति कः न जानीयात्। किमत्र बहुनोक्तेन शास्त्रकोटिशतेन च दुर्लभा चित्रविश्रान्तिर्विना गुरुकृपां परम्। तावत् अधुना विशेष संवाद प्रस्तुतिक्रमे सत्यनारायणन् आर् वर्येण सह साधितं संवादम् अत्र प्रदर्शयामः वयम्। वार्तावल्यां तृतीया प्रभागे अद्य अस्माभिः सह संवादाय उपस्थितः अस्ति संस्कृतसम्भाषणानुरक्तः शिक्षाविद् च सत्यनारायणन् आर् महोदयः। महोदय, एतस्मिन् संवादक्रमे वार्तावल्यां भवतः स्वागतं करोमि। नमस्कारः। नमस्कारः। भवान् माम् आहूतवान् तदर्थं धन्यवादः। यथा भवान् जानाति, अहम् इदानीं तु केवलं संस्कृतविद्यार्थी अस्मि। किञ्चित् लोपः जातः, कृपया क्षम्यताम्। सर्वप्रथमं तावत् प्रष्टुमिच्छामि यत् संस्कृताध्ययने रुचिः कथम् उत्पन्ना, पुनश्च कुतः भवान् संस्कृतसम्भाषणं पठितवान्? बाल्यकालात् एव मम गृहे किञ्चित् आध्यात्मिकवातावरणम् आसीत्। दक्षिणभारतगृहेषु यथा भवान् जानाति, बालाः प्रातः सायं श्लोकान् पठन्ति। मम फेवरेट् एकः अस्ति शङ्कराचार्य आदिशङ्करकृतम् एकः काव्यमस्ति कनकधारास्तोत्रं। तन्मध्ये अस्ति अङ्गं हरे फुलकभूषणमाश्रयन्तीं भृङ्गाङ्गने विमुकुलावरणं तमालम् आङ्गीकृता अखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताय मुक्ता मुहुर्विदधति वदने मुरारे प्रेमद्रप्रा प्रणयितानि गतागतानि इति। श्लोकपठनसामर्थ्यं किञ्चित् अभवत्, परन्तु सम्भाषणसामर्थ्यं न। 2015 मध्ये अहं संस्कृतभारती गत्वा सम्भाषणशिबिरम् अटेण्ड् कृत्वा प्रारम्भं कृतवान्। सम्भाषणयात्रा संस्कृतमध्ये। गृहे इदानीम् अहं केवलं संस्कृते नैव सम्भाषणं करोमि, केवलं संस्कृतमध्ये एव अहं करोमि, परन्तु फीड्बैक् केवलं तमिळम् आङ्ग्लमध्ये आगच्छति। तत् हैण्डिकेप् अस्ति। पुनः संस्कृतभारती गत्वा किञ्चित् इम्प्रूव् करणीयम् इति मम ध्येयः। वयं किमपि कार्यं कुर्मः तस्य किञ्चन विशिष्टं प्रयोजनं भवति। एतत् कथनमपि अस्ति यत् प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते। तर्हि वयं ज्ञातुम् इच्छामः वस्तुतः भवतः किं प्रयोजनमस्ति संस्कृताध्ययनस्य? मैं थोड़ा भाषा अनुरागी हूँ। आई लव लैंग्वेजेस। उसमें मेरी मातृभाषा तमिल है, जो आप जानते हैं प्राचीनतम भाषा अस्ति, प्राचीनतमा भाषा अस्ति। तेलुगु मध्ये मम अर्ली एजुकेशन् अभवत् हैदराबाद नगरे। उर्दू अपि अहं पठितवान् और उर्दू में मैंने 3 किताबें भी लिखी हैं, कविताएं, जैसे
एक मैंने अपने कंपनी किमपि श्रावयतु। एक नई सुबह का आगाज़ शायद यहीं से हो, एक नई सुबह का आगाज़ शायद यहीं से हो, रुखसते लैल और रोशन जहाँ शायद यहीं से हो, दराज से खून जिगर जिस चमन को सींच रहे थे, उस चमन में आमदे बहार शायद यहीं से हो। ये मैंने करियर लॉन्चर के लिए लिखा था एक इम्पॉर्टेंट एनुअल डे के संदर्भ में। शोभन। उसी तरह से मैं चाहता हूँ, एटलीस्ट ये चैलेंज करना चाहता हूँ खुद को कि संस्कृत को मैं इस तरह पढ़ पाऊँ क्या, जहाँ पर मैं सोच सकूँ कि कुछ कविताएं लिख पाऊँ, कुछ अनुवाद कर पाऊँ। ये मेरी एक थोड़ी सी प्रयोजनमस्ति, लक्ष्यमस्ति, इच्छा अस्ति। कर्तुं शक्नोमि वा न शक्नोमि वा इति समयमेव वदिष्यति। यथा अहं जानामि भवान् शिक्षणक्षेत्रेण सम्बद्धः अस्ति। विविधेषु प्रशिक्षणसंस्थानेषु भवान् प्रशिक्षणार्थमपि गच्छति। वस्तुतः कुत्र कुत्र संस्कृतछात्रेभ्यः वृत्तेः अवसरान् भवान् पश्यति? यदि अहं भविष्ये पश्यामि चेत् अनेकेषु कार्येषु आक्युपेशन्स् मध्ये संस्कृतस्य एप्लिकेशन् इतोपि वृद्धा भविष्यति। अनुवादम्, अनुसन्धाने पत्रकारितायां रिसर्च मध्ये टेक्नोलॉजी, it is said that Sanskrit is closest to being suitable for algorithm writing for computer languages. So as the world progresses and as India goes from $3 trillion economy to $10 trillion economies, there will be still a lot of interest in India, about India and about Indian knowledge systems all over the world. And I won't be surprised if Sanskrit as a language will become an essential core subject in every graduate and postgraduate programs. Even if you now see IIM Bangalore, we have a professor called Professor Mahadevan. He is a very passionate Sanskrit scholar, and he brings that into the classroom. It could be strategy, it could be economics, but if you understand Sanskrit, you will pick something there. Aham yada Raghuvamsham pathami, Raghuvamsha kavye leadership qualities kim asti, beautifully enunciated asti. Shloka after shloka after shloka, it is defining. I'm trying to recall that particular shloka. Bhima kantair nrupagunaihi yad babuvo upajivina agrishasya abhigamyasya yadav ratre ivarjuna. It is talking about that quality of a king is one who invokes two things in a person. Like Arnava, like the sea, he is very attractive. You want to go to the leader so that you can learn from him. At the same time, like the sea, he also is a little scary. And I could relate with it when I was reading this shloka in Raghuvamsham. And there are hundreds of such shlokas. You take any of these kavyas, even Gita. It is an ancient solution to every modern leadership problem. You don't have to look any place else. Duvidha asti chet समाधानं भगवद्गीतायां लभते. स्पेसिफिक चैप्टर गच्छतु समाधानं भविष्यति गीता मध्ये एव. अहं मम छात्रान् सदैव वदामि, स्वदेशे पूज्यते राजा, विद्वान् सर्वत्र पूज्यते. संस्कृतज्ञानः कुत्र कुत्र एप्लिकेशन् भवति इति, it is still a jury out there. It will happen in every field. But if you are learned, if you are seen as somebody who's full of knowledge and wisdom, I think opportunities will come to you in many more ways than you can imagine. And I always believe that knowledge is not necessary only for vrittihi. Dhanarjitarthameva pathanam karaniyam iti na.
You have to do it to broaden your horizons. यथा भवान् उक्तवान् भवान् विविधाः भाषाः जानाति, भवतः प्रवासः अपि विदेशेषु भवति एव। वस्तुतः कुत्र कुत्र भवान् संस्कृतभाषायाः प्रभावं दृष्टवान्? In the last decade मैं जहाँ भी जाता हूँ 2-3 चीज़ों का हमेशा एको मिलता है in the context of India. One is Sanskrit, second is yoga, third is Ayurveda. जहाँ भी आप जाएंगे, अगर किसी को इंडिया की ओर रुचि है, इंटरेस्ट है, तो ये तीनों तो शुरू में ही आ जाते हैं एंड देन इट इज़ लेफ्ट टू वो कितने इंटरेस्टेड हैं, पासिंग इंटरेस्ट है या बहुत इंटरेस्टेड है। मेरे भी ऐसे दोस्त लोग हैं जो विदेशी हैं, हिंदुस्तानी मूल्य के नहीं हैं, वो लोग वाइट कॉकेजियंस, दे आर स्टडीइंग रिमोटली संस्कृत फ्रॉम सम गुरु इन मैसूर, सम गुरु इन ऋषिकेश, और यहाँ पर आते हैं, वो एक कपल है, वो यहाँ आते हैं, 3-3, 4-4 महीने रहते हैं, रिफ्रेशर कोर्स करते हैं, वापस चले जाते हैं। ऐसा बहुत कॉमनली होने लग रहा है। मुझे लगता है कि ये अभी शुरुआत है, बहुत अर्ली डेज है। स्टडी इन इंडिया प्रोग्राम के तहत और हमारे संस्कृत यूनिवर्सिटी शुरू हुए हैं, इसमें 20-30% फॉरेन स्टूडेंट्स हों तो मुझे कोई ताज्जुब नहीं होगा। अन्तिमं तावत् वार्तावली अस्माकं प्रसिद्धः संस्कृतकार्यक्रमः अस्ति। अस्माकं दर्शकेभ्यः भवदीयः कः सन्देशः अस्ति? मुझे हमेशा ही लगा है कि वार्तावली जो काम कर रहा है ये बहुत अद्भुत है। मेरा ये आशा है कि आपका संस्कृत चैनल 24 आवर्स का हो तो कितना अच्छा रहेगा। और मैं एक्चुअली ये भी सोच रहा था कि क्रिकेट कमेंट्री 6-7-8 भाषाओं में शुरू हो चुका है, इसको आप जैसे लोग शायद संस्कृत में भी शुरू करना चाहिए ताकि यूथ इसकी ओर आ सके। तो मेरा ये मैसेज होगा उनको कि मातृभाषा के साथ संस्कृत को भी पिक करें, इंग्लिश को भी पिक करें। एक ऑक्यूपेशनल इंश्योरेंस देता है, दूसरा डेप्थ ऑफ नॉलेज देता है एंड फ्यूचर के लिए बहुत ज़रूरी है। और वार्तावली को भी जितना हो सके उसके प्रचार में, उसके प्रसार में योगदान दें। ये मेरा आपके ज़रिए, आप ही के बारे में मैं विनती करूँगा सब युवाओं के साथ। अस्तु महोदय, एतस्मै संवादाय भवान् समयं कल्पितवान्, तदर्थं वार्तावली गणपक्षतः दूरदर्शन समाचारपक्षतः च हार्दिकान् धन्यवादान् ज्ञापयामि। नमस्कारः। धन्यवादः। शोभनम्। एकमप्यक्षरं यस्तु गुरुः शिष्ये निवेदयेत्, पृथिव्या नास्ति तद्द्रव्यं यद्दत्त्वा ह्यनृणी भवेत्। सम्यक्। सम्प्रति गुरोः गुरुत्ववर्धिकायाः मातुः सरस्वत्याः समाराधनाय अस्ति अवसरः एषः। दर्शकाः, संस्कृतसङ्गीतनिर्झर्यां भवन्तु भवन्तः लीनाः सरस्वती समाराधनं हि एतं श्रुत्वा। भासा कुंदेन्दु शंखस्फटिक मणिनिभा भासमाना समाना, सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना। दर्शकाः, सरस्वती स्तवेन सह एव अधुना कथंचित् संस्कृत शिक्षादीप प्रज्वालक भूताः अपि वयं भवद्भिः अनुज्ञापनीयाः। पुनरपि अभिनवम् अंकं समादाय वयम् आयास्यामः इति सविनयं स्मारयन्तः सर्वेभ्यः विनिवेदयामः पुनर्नमः। सरस्वती